श्री शनि कवचम्। अस्य श्री शनैश्चर कवच स्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता संबीजम् वाम शक्तिः यम कीलकम्। मम शनैश्चर कृत पीडा परिहारार्थे जपे विनियोगः। चतुर्भुजं शनिं देवं चापतोणी कृपाणकम्। वरदं भीमद्रष्टं च नीलांगं वरभूषणं। नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं। ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं ग्रथसंस्थितं। सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च मम अङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणी कृपाणकम्। वरदं भीमद्रष्टं च नीलांगं वरभूषणं। नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं। ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं ग्रथसंस्थितं। सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च मम अङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणी कृपाणकम्। वरदं भीमद्रष्टं च नीलांगं वरभूषणं। नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं। ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं ग्रथसंस्थितं। सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च मम अङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणी कृपाणकम्।
वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां
ध्यायेद्ग्रहगणोत्तमम् शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैकलङ्कृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः
कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जंगे मे मंगलप्रदः गुल्फो गुणाकरः पातु पादो मे पंगुपादकः सर्वाणि च ममंगानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलंकृतं ज्वालोर्ध्वौ मुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृधसंस्थितं सर्वपीडाहारं नृणां ध्यायेत् गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जंगे मे मंगलप्रदः गुल्फो गुणाकरः पातु पादो मे पंगुपादकः सर्वाणि च ममंगानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनि कवचं श्री शनैश्चरार्पणमस्तु। ओम शनैश्चराय नमः।